श्री सांब सदा शिवाय नमः। श्री रुद्र द्वादश नाम शिव स्तोत्र में भगवान शिव के 12 नामों का दिव्य उल्लेख किया गया है। इनमें से एक एक भगवान शिव का नाम अत्यंत ही प्रभावशाली है, जो आपके अनंत जन्मों के दुख और दरिद्रता का नाश करने में सक्षम है। जो भी भक्त इन दिव्य और अति पावन नामों को तीनों समय अर्थात सुबह, दोपहर और शाम को नित्य श्रवण करता है, वह भगवान शिव की कृपा का पात्र हो जाता है। उसे इस सृष्टि के समस्त सुखों की प्राप्ति होती है, अपार ऐश्वर्य की प्राप्ति होती है और अंत में भगवान भोलेनाथ का दिव्य धाम प्राप्त होता है। तो आइए इस पवित्र और अति पावन स्तोत्र को श्रवण करते हैं। श्री रुद्र द्वादश नाम स्तोत्रम। प्रथमं तु महादेवं, द्वितीयं तु महेश्वरं, तृतीयं शंकरं प्रोक्तं, चतुर्थं वृषभध्वजं, पंचमं पृथ्वीवासं च, षष्ठं कामांगनाशनं, सप्तमं देवदेवेशं, श्रीकंठं चाष्टमं तथा, नवमं तु हरं देवं, दशमं पार्वतीपतिं, रुद्रमेकादशं प्रोक्तं, द्वादशं शिवमुच्यते। एतद्द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः, गोग्नश्चैव कृतघ्नश्च, भ्रूहणा गुरुतल्पगः, स्त्रीवालघातकश्चैव, सुरापो वृषलीपतिः, सर्वं नाशयते पापं, शिवलोकं स गच्छति। शुद्धस्फटिकसङ्काशं, त्रिनेत्रं चन्द्रशेखरं, इन्दुमण्डलमध्यस्थं, वन्दे देवं सदाशिवं। प्रथमं तु महादेवं, द्वितीयं तु महेश्वरं, तृतीयं शंकरं प्रोक्तं, चतुर्थं वृषभध्वजं, पंचमं पृथ्वीवासं च, षष्ठं कामांगनाशनं, सप्तमं देवदेवेशं, श्रीकंठं चाष्टमं तथा, नवमं तु हरं देवं, दशमं पार्वतीपतिं, रुद्रमेकादशं प्रोक्तं, द्वादशं शिवमुच्यते। एतद्द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः, गोग्नश्चैव कृतघ्नश्च, भ्रूहणा गुरुतल्पगः, स्त्रीवालघातकश्चैव, सुरापो वृषलीपतिः, सर्वं नाशयते पापं, शिवलोकं स गच्छति। शुद्धस्फटिकसङ्काशं, त्रिनेत्रं चन्द्रशेखरं, इन्दुमण्डलमध्यस्थं, वन्दे देवं सदाशिवं। प्रथमं तु महादेवं, द्वितीयं तु महेश्वरं, तृतीयं शंकरं प्रोक्तं, चतुर्थं वृषभध्वजं, पंचमं पृथ्वीवासं च, षष्ठं कामांगनाशनं, सप्तमं देवदेवेशं, श्रीकंठं चाष्टमं तथा, नवमं तु हरं देवं, दशमं पार्वतीपतिं, रुद्रमेकादशं प्रोक्तं, द्वादशं शिवमुच्यते। एतद्द्वादश नामानि
त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम्
इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति। शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति। शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति। शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं
श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोग्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं पृथ्वीवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोग्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवं प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं पृथ्वीवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोग्नश्चैव कृतघ्नश्च भ्रूहणा गुरुतल्पगः स्त्रीवालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयते पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवम्